जय श्री कुलदेवता। यह स्तोत्र माता दुर्गा के तीसरे स्वरूप चंद्रघंटा को समर्पित है। इसका पाठ करने से भक्तों को धन संपत्ति, व्यापार में वृद्धि तथा रोग और शोक से मुक्ति मिलती है। माँ चंद्रघंटा की कृपा से सभी संकटों का नाश होता है और हर मनोकामना पूर्ण होती है। आज तृतीय नवरात्रि में इस स्तोत्र को जरूर सुने। श्री चंद्रघंटा स्तोत्रम्। प्रणमामि चंद्रघंटां शान्ताकृतिं महोज्ज्वलां तपस्तेजोमयीं देवीं घोररूपेण रञ्जितां घण्टानादेन या देवी दानवेषु भयङ्करा शत्रूणां नाशिका नित्यं तां नमामि वरप्रदां। ब्रह्मरूपेण सम्भूता दुर्गा त्वं भक्तिदायिनी सर्वविघ्नहरा नित्यं पातु मां दुःखनाशिनी। मुखं पातु सुशान्ता त्वं नेत्रे पातु भयङ्करा हृदयं पातु भवानी कण्ठे पातु महेश्वरी हस्तौ पातु वरप्रदा पादौ पातु शुभङ्करी सर्वाङ्गे त्वं हि देवेशे सर्वदा पातु सर्वथा। आरोग्यं पातु देहस्य मनः पातु दयावती धनं पातु कलात्मिका यशः पातु पराक्रमा मार्गे पातु गृहे पातु राजद्वारेऽपि रक्षयेत्। संकटेषु महाकाले शत्रुभ्यः पातु सर्वदा। य इदं पठति स्तोत्रं भक्तिभावेन मानवः चंद्रघंटा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि चंद्रघंटां शान्ताकृतिं महोज्ज्वलां तपस्तेजोमयीं देवीं घोररूपेण रञ्जितां घण्टानादेन या देवी दानवेषु भयङ्करा शत्रूणां नाशिका नित्यं तां नमामि वरप्रदां। ब्रह्मरूपेण सम्भूता दुर्गा त्वं भक्तिदायिनी सर्वविघ्नहरा नित्यं पातु मां दुःखनाशिनी। मुखं पातु सुशान्ता त्वं नेत्रे पातु भयङ्करा हृदयं पातु भवानी कण्ठे पातु महेश्वरी हस्तौ पातु वरप्रदा पादौ पातु शुभङ्करी सर्वाङ्गे त्वं हि देवेशे सर्वदा पातु सर्वथा। आरोग्यं पातु देहस्य मनः पातु दयावती धनं पातु कलात्मिका यशः पातु पराक्रमा मार्गे पातु गृहे पातु राजद्वारेऽपि रक्षयेत्। संकटेषु महाकाले शत्रुभ्यः पातु सर्वदा। य इदं पठति स्तोत्रं भक्तिभावेन मानवः चंद्रघंटा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि चंद्रघंटां शान्ताकृतिं महोज्ज्वलां तपस्तेजोमयीं देवीं घोररूपेण रञ्जितां घण्टानादेन या देवी दानवेषु भयङ्करा शत्रूणां नाशिका नित्यं तां नमामि वरप्रदां। ब्रह्मरूपेण सम्भूता दुर्गा त्वं भक्तिदायिनी सर्वविघ्नहरा नित्यं पातु मां दुःखनाशिनी। मुखं पातु सुशान्ता त्वं नेत्रे पातु भयङ्करा हृदयं पातु भवानी कण्ठे पातु महेश्वरी हस्तौ पातु वरप्रदा पादौ पातु शुभङ्करी सर्वाङ्गे त्वं हि देवेशे सर्वदा पातु सर्वथा। आरोग्यं पातु देहस्य, मनः पातु दयावती, धनं पातु कलात्मिका, यशः पातु पराक्रमा, मार्गे पातु गृहे पातु, राजद्वारेऽपि रक्षयेत्। सङ्कटेषु महाकाले शत्रुभ्यः पातु सर्वदा। य इदं पठति स्तोत्रं भक्तिभावेन मानवः, चन्द्रघण्टा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि चन्द्रघण्टां शान्ताकृतिं महोज्ज्वलां, तपस्तेजोमयीं देवीं घोररूपेण रञ्जितां। घण्टानादेन या देवी दानवेषु भयङ्करा, शत्रूणां नाशिका नित्यं तां नमामि वरप्रदां। ब्रह्मरूपेण सम्भूता दुर्गा त्वं भक्तिदायिनी, सर्वविघ्नहरा नित्यं पातु मां दुःखनाशिनी। मुखं पातु सुशान्ता त्वं, नेत्रे पातु भयङ्करा, हृदयं पातु भवानी, कण्ठे पातु महेश्वरी, हस्तौ पातु वरप्रदा, पादौ पातु शुभङ्करी। सर्वाङ्गे त्वं हि देवेशे सर्वदा पातु सर्वथा। आरोग्यं पातु देहस्य, मनः पातु दयावती, धनं पातु कलात्मिका, यशः पातु पराक्रमा, मार्गे पातु गृहे पातु, राजद्वारेऽपि रक्षयेत्। सङ्कटेषु महाकाले शत्रुभ्यः पातु सर्वदा। य इदं पठति स्तोत्रं भक्तिभावेन मानवः, चन्द्रघण्टा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि चन्द्रघण्टां शान्ताकृतिं महोज्ज्वलां, तपस्तेजोमयीं देवीं घोररूपेण रञ्जितां। घण्टानादेन या देवी दानवेषु भयङ्करा, शत्रूणां नाशिका नित्यं तां नमामि वरप्रदां। ब्रह्मरूपेण सम्भूता दुर्गा त्वं भक्तिदायिनी, सर्वविघ्नहरा नित्यं पातु मां दुःखनाशिनी। मुखं पातु सुशान्ता त्वं, नेत्रे पातु भयङ्करा, हृदयं पातु भवानी, कण्ठे पातु महेश्वरी, हस्तौ पातु वरप्रदा, पादौ पातु शुभङ्करी। सर्वाङ्गे त्वं हि देवेशे सर्वदा पातु सर्वथा। आरोग्यं पातु देहस्य, मनः पातु दयावती, धनं पातु कलात्मिका, यशः पातु पराक्रमा, मार्गे पातु गृहे पातु, राजद्वारेऽपि रक्षयेत्। सङ्कटेषु महाकाले शत्रुभ्यः पातु सर्वदा। य इदं पठति स्तोत्रं भक्तिभावेन मानवः, चन्द्रघण्टा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि चन्द्रघण्टां शान्ताकृतिं महोज्ज्वलां, तपस्तेजोमयीं देवीं घोररूपेण रञ्जितां। घण्टानादेन या देवी दानवेषु भयङ्करा, शत्रूणां नाशिका नित्यं तां नमामि वरप्रदां। ब्रह्मरूपेण सम्भूता दुर्गा त्वं भक्तिदायिनी, सर्वविघ्नहरा नित्यं पातु मां दुःखनाशिनी। मुखं पातु सुशान्ता त्वं, नेत्रे पातु भयङ्करा, हृदयं पातु भवानी, कण्ठे पातु महेश्वरी, हस्तौ पातु वरप्रदा, पादौ पातु शुभङ्करी। सर्वाङ्गे त्वं हि देवेशे सर्वदा पातु सर्वथा। आरोग्यं पातु देहस्य, मनः पातु दयावती, धनं पातु कलात्मिका, यशः पातु पराक्रमा, मार्गे पातु गृहे पातु, राजद्वारेऽपि रक्षयेत्, सङ्कटेषु महाकाली शत्रुभ्यः पातु सर्वदा। य इदं पठति स्तोत्रं भक्तिभावेन मानवः, चन्द्रघण्टा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि चन्द्रघण्टां शान्ताकृतिं महोज्ज्वलां, तपस्तेजोमयीं देवीं घोररूपेण रञ्जितां, घण्टानादेन या देवी दानवेषु भयङ्करा, शत्रूणां नाशिका नित्यं तां नमामि वरप्रदां। ब्रह्मरूपेण सम्भूता दुर्गा त्वं भक्तिदायिनी, सर्वविघ्नहरा नित्यं पातु मां दुःखनाशिनी। मुखं पातु सुशान्ता त्वं, नेत्रे पातु भयङ्करा, हृदयं पातु भवानी, कण्ठे पातु महेश्वरी, हस्तौ पातु वरप्रदा, पादौ पातु शुभङ्करी, सर्वाङ्गे त्वं हि देवेशे सर्वदा पातु सर्वथा। आरोग्यं पातु देहस्य, मनः पातु दयावती, धनं पातु कलात्मिका, यशः पातु पराक्रमा, मार्गे पातु गृहे पातु, राजद्वारेऽपि रक्षयेत्, सङ्कटेषु महाकाली शत्रुभ्यः पातु सर्वदा। य इदं पठति स्तोत्रं भक्तिभावेन मानवः, चन्द्रघण्टा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि चन्द्रघण्टां शान्ताकृतिं महोज्ज्वलां, तपस्तेजोमयीं देवीं घोररूपेण रञ्जितां, घण्टानादेन या देवी दानवेषु भयङ्करा, शत्रूणां नाशिका नित्यं तां नमामि वरप्रदां। ब्रह्मरूपेण सम्भूता दुर्गा त्वं भक्तिदायिनी, सर्वविघ्नहरा नित्यं पातु मां दुःखनाशिनी। मुखं पातु सुशान्ता त्वं, नेत्रे पातु भयङ्करा, हृदयं पातु भवानी, कण्ठे पातु महेश्वरी, हस्तौ पातु वरप्रदा, पादौ पातु शुभङ्करी, सर्वाङ्गे त्वं हि देवेशे सर्वदा पातु सर्वथा। आरोग्यं पातु देहस्य, मनः पातु दयावती, धनं पातु कलात्मिका, यशः पातु पराक्रमा, मार्गे पातु गृहे पातु, राजद्वारेऽपि रक्षयेत्, सङ्कटेषु महाकाली शत्रुभ्यः पातु सर्वदा। य इदं पठति स्तोत्रं भक्तिभावेन मानवः, चन्द्रघण्टा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि चन्द्रघण्टां शान्ताकृतिं महोज्ज्वलां, तपस्तेजोमयीं देवीं घोररूपेण रञ्जितां, घण्टानादेन या देवी दानवेषु भयङ्करा, शत्रूणां नाशिका नित्यं तां नमामि वरप्रदां। ब्रह्मरूपेण सम्भूता दुर्गा त्वं भक्तिदायिनी, सर्वविघ्नहरा नित्यं पातु मां दुःखनाशिनी। मुखं पातु सुशान्ता त्वं, नेत्रे पातु भयङ्करा, हृदयं पातु भवानी, कण्ठे पातु महेश्वरी, हस्तौ पातु वरप्रदा, पादौ पातु शुभङ्करी, सर्वाङ्गे त्वं हि देवेशे सर्वदा पातु सर्वथा। आरोग्यं पातु देहस्य, मनः पातु दयावती, धनं पातु कलात्मिका, यशः पातु पराक्रमा, मार्गे पातु गृहे पातु, राजद्वारेऽपि रक्षयेत्। सङ्कटेषु महाकाली शत्रुभ्यः पातु सर्वदा। य इदं पठति स्तोत्रं भक्तिभावेन मानवः, चन्द्रघण्टा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि चन्द्रघण्टां शान्ताकृतिं महोज्ज्वलां, तपस्तेजोमयीं देवीं घोररूपेण रञ्जितां। घण्टानादेन या देवी दानवेषु भयङ्करा, शत्रूणां नाशिका नित्यं तां नमामि वरप्रदां। ब्रह्मरूपेण सम्भूता दुर्गा त्वं भक्तिदायिनी, सर्वविघ्नहरा नित्यं पातु मां दुःखनाशिनी। मुखं पातु सुशान्ता त्वं, नेत्रे पातु भयङ्करा, हृदयं पातु भवानी, कण्ठे पातु महेश्वरी, हस्तौ पातु वरप्रदा, पादौ पातु शुभङ्करी। सर्वाङ्गे त्वं हि देवेशे सर्वदा पातु सर्वथा। आरोग्यं पातु देहस्य, मनः पातु दयावती, धनं पातु कलात्मिका, यशः पातु पराक्रमा, मार्गे पातु गृहे पातु, राजद्वारेऽपि रक्षयेत्। सङ्कटेषु महाकाली शत्रुभ्यः पातु सर्वदा। य इदं पठति स्तोत्रं भक्तिभावेन मानवः, चन्द्रघण्टा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि चन्द्रघण्टां शान्ताकृतिं महोज्ज्वलां, तपस्तेजोमयीं देवीं घोररूपेण रञ्जितां। घण्टानादेन या देवी दानवेषु भयङ्करा, शत्रूणां नाशिका नित्यं तां नमामि वरप्रदां। ब्रह्मरूपेण सम्भूता दुर्गा त्वं भक्तिदायिनी, सर्वविघ्नहरा नित्यं पातु मां दुःखनाशिनी। मुखं पातु सुशान्ता त्वं, नेत्रे पातु भयङ्करा, हृदयं पातु भवानी, कण्ठे पातु महेश्वरी, हस्तौ पातु वरप्रदा, पादौ पातु शुभङ्करी। सर्वाङ्गे त्वं हि देवेशे सर्वदा पातु सर्वथा। आरोग्यं पातु देहस्य, मनः पातु दयावती, धनं पातु कलात्मिका, यशः पातु पराक्रमा, मार्गे पातु गृहे पातु, राजद्वारेऽपि रक्षयेत्। सङ्कटेषु महाकाली शत्रुभ्यः पातु सर्वदा। य इदं पठति स्तोत्रं भक्तिभावेन मानवः, चन्द्रघण्टा कृपा तस्य भवेद्धि सर्वसिद्धिदा। श्रीचन्द्रघण्टा स्तोत्रं श्रीचन्द्रघण्टा देव्यार्पणमस्तु।